श्री सूर्याय नमः। श्री आदित्यकवचम्। ॐ अस्य श्रीमदादित्यकवचस्तोत्रमहामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप् जगतिश्छन्दसि घृणिरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकम्। श्रीसूर्यनारायणप्रीत्यर्थे पाठे विनियोगः। ध्यानम् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तुवनं पठनं नाम यस्य सूर्यकवचं सदा। घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः। घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः। स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान्। मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु शिक्किणी। ऊरू पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्तण्डो गलं पातु त्विषां पतिः। पादो ब्रध्नः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मका स्वामिन् नारायण जगत्पते। अयातयामं तं किञ्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः। तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जले पुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा। वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितम्। सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं शतकर्म ब्रह्मवाचकं। मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः। याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ। इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयात् वापि सर्वपापैः प्रमुच्यते। वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात्। ध्यानम् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तुवनं पठनं नाम यस्य सूर्यकवचं सदा। घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः। घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः। स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान्। मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु शिक्किणी। ऊरू पातु सुरश्रेष्ठो जानुनी पातु भास्करः। जङ्घे पातु च मार्तण्डो गलं पातु त्विषां पतिः। पादो ब्रध्नः सदा पातु मित्रोऽपि सकलं वपुः। वेदत्रयात्मका स्वामिन् नारायण जगत्पते। अयातयामं तं किञ्चित् वेदरूपः प्रभाकरः। स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः। साक्षाद्वेदमयो देवो रथारूढः समागतः। तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि। कृताञ्जले पुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा। वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च। ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितम्। सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं। शब्दब्रह्ममयं वेदं शतकर्म ब्रह्मवाचकं। मुनिमध्यापयामास प्रथमं सविता स्वयं। तेन प्रथमदत्तेन वेदेन परमेश्वरः। याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा। ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ। इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं। यः पठेत् शृणुयात् वापि सर्वपापैः प्रमुच्यते। वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात्। ध्यानम् उदयाचलमागत्य वेदरूपमनामयं। तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं। देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं। ध्यायन् स्तुवनं पठनं नाम यस्य सूर्यकवचं सदा। घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे। आदित्यो लोचने पातु श्रुति पातु प्रभाकरः। घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा। जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः। स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः। अहस्करः पातु हस्तौ हृदयं पातु भानुमान्। मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः। द्वादशात्मा कटिं पातु सविता पातु शिक्किणी। ऊरू पातु सुरश्रेष्ठो जानुनी पातु भास्करः। जङ्घे पातु च मार्तण्डो गलं पातु त्विषां पतिः। पादो ब्रध्नः सदा पातु मित्रोऽपि सकलं वपुः। वेदत्रयात्मका स्वामिन् नारायण जगत्पते। अयातयामं तं किञ्चित् वेदरूपः प्रभाकरः। स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः। साक्षाद्वेदमयो देवो रथारूढः समागतः। तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि। कृताञ्जले पुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा। वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च। ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितम्। सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं। शब्दब्रह्ममयं वेदं शतकर्म ब्रह्मवाचकं। मुनिमध्यापयामास प्रथमं सविता स्वयं। तेन प्रथमदत्तेन वेदेन परमेश्वरः। याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा। ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ। इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं। यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते। वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात्। ध्यानम् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तुवनं पठनं नाम यस्य सूर्यकवचं सदा। घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे। आदित्यो लोचने पातु श्रुति पातु प्रभाकरः। घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा। जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः। स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः। अहस्करः पातु हस्तौ हृदयं पातु भानुमान्। मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः। द्वादशात्मा कटिं पातु सविता पातु शिक्किणी। ऊरू पातु सुरश्रेष्ठो जानुनी पातु भास्करः। जङ्घे पातु च मार्तण्डो गलं पातु त्विषां पतिः। पादौ ब्रध्नः सदा पातु मित्रोऽपि सकलं वपुः। वेदत्रयात्मक स्वामिन् नारायण जगत्पते। अयातयामं तं किञ्चित् वेदरूपः प्रभाकरः। स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः। साक्षाद्वेदमयो देवो रथारूढः समागतः। तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिः पुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा। वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितम्। सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं शतकर्म ब्रह्मवाचकं। मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः। याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा। ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ। इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयात् वापि सर्वपापैः प्रमुच्यते। वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात्। ध्यानम् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तुवनं पठनं नाम यस्य सूर्यकवचं सदा। घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे। आदित्यो लोचने पातु श्रुति पातु प्रभाकरः। घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा। जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः। स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः। अहस्करः पातु हस्तौ हृदयं पातु भानुमान्। मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः। द्वादशात्मा कटिं पातु सविता पातु शिक्किणी। ऊरू पातु सुरश्रेष्ठो जानुनी पातु भास्करः। जङ्घे पातु च मार्तण्डो गलं पातु त्विषां पतिः। पादौ ब्रध्नः सदा पातु मित्रोऽपि सकलं वपुः। वेदत्रयात्मक स्वामिन् नारायण जगत्पते। अयातयामं तं किञ्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः। तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जले पुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा। वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितम्। सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं शतकर्म ब्रह्मवाचकं। मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः। याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ। इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयात् वापि सर्वपापैः प्रमुच्यते। वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात्। ध्यानम् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तुवनं पठनं नाम यस्य सूर्यकवचं सदा। घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः। घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः। स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान्। मध्यं च पातु सप्ताश्वो नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु शिक्किणी। ऊरू पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्तण्डो गलं पातु त्विषां पतिः। पादौ ब्रध्नः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते। अयातयामं तं किञ्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः। तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जले पुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा। वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितम्। सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं शतकर्म ब्रह्मवाचकं। मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः। याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ। इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयात् वापि सर्वपापैः प्रमुच्यते। वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात्। ध्यानम् उदयाचलमागत्य वेदरूपमनामयं। तुष्टाव परया भक्त्या वालखिल्यादिभिर्वृतम्। देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तुवनं पठनं नाम यस्य सूर्यकवचं सदा। घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे। आदित्यो लोचने पातु श्रुति पातु प्रभाकरः। घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा। जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः। स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः। अहस्करः पातु हस्तौ हृदयं पातु भानुमान्। मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः। द्वादशात्मा कटिं पातु सविता पातु शिक्किणी। ऊरू पातु सुरश्रेष्ठो जानुनी पातु भास्करः। जङ्घे पातु च मार्तण्डो गलं पातु त्विषां पतिः। पादौ ब्रध्नः सदा पातु मित्रोऽपि सकलं वपुः। वेदत्रयात्मक स्वामिन् नारायण जगत्पते। अयातयामं तं किञ्चित् वेदरूपः प्रभाकरः। स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः। साक्षाद्वेदमयो देवो रथारूढः समागतः। तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि। कृताञ्जलिः पुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा। वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च। ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितम्। सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं। शब्दब्रह्ममयं वेदं शतकर्म ब्रह्मवाचकं। मुनिमध्यापयामास प्रथमं सविता स्वयं। तेन प्रथमदत्तेन वेदेन परमेश्वरः। याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा। ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ। इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं। यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते। वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात्। ध्यानम् उदयाचलमागत्य वेदरूपमनामयं। तुष्टाव परया भक्त्या वालखिल्यादिभिर्वृतम्। देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं। ध्यायन् स्तुवनं पठनं नाम यस्य सूर्यकवचं सदा। घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे। आदित्यो लोचने पातु श्रुति पातु प्रभाकरः। घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा। जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः। स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः। अहस्करः पातु हस्तौ हृदयं पातु भानुमान्। मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः। द्वादशात्मा कटिं पातु सविता पातु शिक्किणी। ऊरू पातु सुरश्रेष्ठो जानुनी पातु भास्करः। जङ्घे पातु च मार्तण्डो गलं पातु त्विषां पतिः। पादौ ब्रध्नः सदा पातु मित्रोऽपि सकलं वपुः। वेदत्रयात्मक स्वामिन् नारायण जगत्पते। अयातयामं तं किञ्चित् वेदरूपः प्रभाकरः। स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः। साक्षाद्वेदमयो देवो। रथारूढः समागतः। तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलि पुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा। वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितम्। सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं शतकर्म ब्रह्मवाचकं। मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः। याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ। इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयात् वापि सर्वपापैः प्रमुच्यते। वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात्।